ॐ बर्हापीडन्नटवरवपुः कर्णयोः कर्णिकारं बिभ्रद्वासः कनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणोरधरसुधया पूरयन् गोपवृन्दैः वृन्दारण्यं स्वपदरमणं प्राविशद्गीतकीर्तिः इति वेणुरवं राजं सर्वभूतमनोहरं श्रुत्वा व्रजस्त्रियः सर्वा वर्णयन्त्योभिरेभिरे गोप्य ऊचुः अक्षण्वतां फलमिदन्न परं विदामः सख्यः पशूननुविवेशयतोर्भयस्यैः वक्त्रं व्रजेषु सुतयोरनुवेनुदुष्टं यैर्वा निपीतमनुरक्तकटाक्षमोक्षं चूतप्रबालबर्हस्तबकोत्पलाब्ज मालानुवृत्तपरिधानविचित्रवेषौ मध्ये विरेजतुरलं पशुपालगोष्ठ्यां रङ्गे यथा नटवरौ क्वचगायमानौ गोप्यः किमाशरदयं कुशलं स्म वेणुः दामोदराधरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवशिष्टरसं हृदिन्यः हृष्यत्वचोऽश्रुमुमुचुस्तरवो यथार्याः वृन्दावनं सखि भुवो वितनोति कीर्तिं यद्देवकीसुतपदाम्बुजलब्धलक्ष्मी गोविन्दवेणुमनुमत्तमयूरनृत्यं प्रेक्ष्याद्विसान्त्वपरतान्यसमस्तसत्त्वं धन्यास्म मूढमतयोऽपि हरिण्य एता यानन्दनन्दनमुपात्तविचित्रवेषम् आकर्ण्यवेणुरणितं सह कृष्णसाराः पूजां दधुर्विरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वनिसो वनितोत्सवरूपशीलं श्रुत्वा च तत्पणितवेणुविचित्रगीतं देव्यो विमानगतय स्मरन्न सारा भ्रश्यत्प्रसूनकवरा मुहुर्विनीभ्यः गावश्च कृष्णमुखनिर्गतवेणुगीता पीयूषमुत्तभितकर्णपुटैः पिबन्त्यः शावास्मतस्तनपयः कबलास्मतस्थुः गोविन्दमात्मनिदुषाश्रुकला स्पृशन्त्यः प्रायोपताम्बविहगामनयो वनेऽस्मिन् कृष्णे क्षितं तदुदितं कलवेणुगीतम् आरुह्य ये द्रुमभुजान् रुचिरप्रबालान् शृण्वन्त्यमीलितदृशो विगतान्यवाचः नद्यस्तदा तदुपधार्य मुकुन्दगीतम् आवर्तलक्षितमनो भवभग्नवेगाः आलिङ्गनस्थगितमूर्मिभुजैर्मुरारेः गृह्णन्ति पादयुगलं कमलोपहाराः दृष्ट्वा तपे व्रजपशून् सह रामगोपैः सञ्चारयन्तमनुवेणुमुदीरयन्तं प्रेमप्रवृद्ध कुसुमावलीभिः सख्युर्व्यथात् स्ववपुषाम्बुद आतपत्रं पूर्णाः पुलिन्द्य उरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितास्तनमण्डितेन तद्दर्शनस्मरुजस्तृणरूषितेन लिम्प्यन्त्य आननकुचेषु जहुस्तदाधिं हन्तायमद्रिजबला हरिदासवर्यो यद्रामकृष्णचरणस्पर्शप्रमोदः मानन्तनोति सह गोगणयोस्तयोर्यत् पानीयसूयवसकन्दरकन्दमूलैः गागोपकैरनुवनं नयतोरुदार वेणुस्वनैः कलपदैस्तनुभृत्सु सख्यः अस्पन्दनं गतिमताम्बुलरस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विधा भगवतो या वृन्दावनचारिणः वर्णयन्त्यो मिथो गोप्यः क्रीडास्तन्मयतां ययुः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे वेणुगीतन्नामैकोविंशोत्सवः। श्रीकृष्णार्पणमस्तु।